लक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा। पराङ्कुशोपाशं भीतिमुद्राङ्गनैर्वहन्तीं कमलासनस्थां बालार्ककोटिप्रतिभां भजेऽहमम्बां ज्योतीश्वरीं तां। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके देवी नारायणि नमोऽस्तु। महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ विष्णोर्नदं वीर्याभिप्रबोधं यत्पार्थिवार्णोरजागं श्रेयस्कभायपुत्रकं ततस्तं विचक्रमाणस्त्रोभोलिकाय विष्णोरवादमसि विष्णोः पृष्ठमसि विष्णोऽत्र विष्णोस्युरसि विष्णो ध्रुवमसि वैष्णवमसि विष्णवे त्वा तदस्य प्रियमविपादस्यान्नरो यत्र देव इव वदन्ति गुरुक्रमस्य न हि बन्धनित्य विष्णोः पदे परमे बद्धं सः उदद्विष्णुस्तमदो वीर्याय मृगेण भीमाजुजुरोदृष्टा यस्या।